ॐ श्रीविष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहु क्षीरब्धीतनयाचितः इन्दिरा पुण्डरी काक्षा गरुडवाहनः भर्गविशेष पर्यङ्को जनार्दनः स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखिप्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः भक्तप्रिया दानवार्य अम्बिका मधुसूदनः वैष्णवी ेवकी पुत्रो रूक्मिणी केशिमर्दनः वरलक्ष्मी जगन्नाथ किरवाणी हलायुधः नित्या सत्यव्रतो गौरीश्री कान्ता सुरेश्वरः नारायणी हृषिकेश पद्महस्ता त्रिविक्रमः माधवी पद्मनाभ्य स्वर्णवर्णानिरीश्वरः सतीपितां वरशान्ता वनमाली क्षमा नगः जयप्रदा वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो माया कंस विदारणः महेश्वरी महादेवो परमा पुण्यविग्रह क्रमामुकुन्द सुमुखी मुचुकुन्द वरप्रदः वेदवेद्याब्धिजा माता सुरूपार्केन्दुलोचनः पुण्याङ्गना पुण्यपादो पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः यज्ञरूपा यज्ञ भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रिया स्तोत्रकारः सुकुमारी मानिनी मानिनीमन्दरधरो सावित्री जन्मवर्जितः मन्त्रगोप्त्री महिश्वासो योगिनी योगवल्लभः जयप्रदा जयकर रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठित्रा तरुत्थाय सर्वदा विजयी भवेत् ॐ श्रीविष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुक्षिरब्धीतनयाचितः इन्दिरा पुण्डरी काक्षा रमाङ्गरुडवाहनः भर्गविशेषपर्यङ्को विशा लक्ष् जनार्दनः स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखिप्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः भक्तप्रिया दानवार्य अम्बिका मधुसूदनः वैष्णवी देव ी पुत्रो रूक्मिणी केशिमर्दनः वरलक्ष्मी जगन्नाथ किरवाणी हलायुधः नित्या सत्यव्रतो गौरीश्री कान्ता सुरेश्वरः नारायणी हृषिकेश पद्महस्ताव त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णानिरीश्वरः सतीपितां वर्षान्ता वनमाली क्षमानगः नगः जयप्रदा बलिध्वंसि वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो मायाकंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रह क्रमामुकुन्द सुमुखि मुशुकुन्द वरप्रदः वेदवेद्याब्धिजा माता सुरूपार्तेन्दुलोचनः पुण्याङ्गना पुण्यपादो पावनी पुण्यकिर् विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्ता भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सवर्णकः मानिनी मन्दरधरो सावित्री जन्मवर्जितः मन्त्रगोप्त्रि महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्ना नारायणस्य च यः पठित्रा तरुत्थाय सर्वदा विजयी भवे श्रीविष्णु कमलाशाङ्गी लक्ष्मीर्वैकुण्ठ नायकः पद्मालया चतुर्बाहु क्षीरब्धीचितः इण्डरी काक्षा गरुडवाहनः भर्गविशेष पर्यङ्को जनार्दनः स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखिप्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः भक्तप्रिया दानवार्य अम्बिका मधुसूदनः वैष्णवीदेव ि पुत्रो रुक्मिणी केशिमर्दनः वरलक्ष्मी जगन्नाथ किरवाणी हलायुधः नित्या सत्यव्रतो गौरीश्री कान्ता सुरेश्वरः नारायणी हृषिकेश पद्महस्ता त्रिविक्रमः माधवी पद्मनाभ्य स्वर्णवर्णानिरीश्वरः सती पितां वर्षान्ता वनमाली क्षमानगः जयप्रदा बलिध्वंसि वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो माया कंस वि महेश्वरि महादेव परमा पुण्यविग्रहमुखीन्दरप्रदः पुण्याङ्गना पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः यज्ञरूपा यज्ञ भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रिया स्तोत्रकारः कुमारीसवर्णकः मानिनीमन्दरधरो सावित्री जन्मवर्जितः मन्त्रगोप्त्री महिश्वासो योगिनी योगवल्लभः जयप्रदा जय रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठित्रा तरुत्थाय सर्वदा विजयी भवे ॐ श्रीविष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुक्षिरब्धीतनयाचितः इन्दिरा पुण्डरी काक्षा रमा गरुडवाहनः भर्गविशेषपर्यङ्को विशा जनार्दनः स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखिप्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः भक्तप्रिया दानवार्य अम्बिका मधुसूदनः वैष्णवी ेवकी पुत्रो रूक्मिणी केशिमर्दनः वरलक्ष्मी जगन्नाथ किरवाणी हलायुधः नित्या सत्यव्रतो गौरीश्री कान्ता सुरेश्वरः नारायणी हृषिकेश पद्महस्ता त्रिविक्रमः माधवी पद्मनाभ्य स्वर्णवर्णानिरीश्वरः सतीपिताम् वर्षान्ता वनमाली क्षमानगः नगः जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो माया कंस महेश्वरि महादेव परमा पुण्यविग्रह क्रमामुकुन्द सुमुखी मुशुकुन्द वरप्रदः वेदवेद्याब्धिजा माता सुरूपार्तेन्दुलोचनः पुण्याङ्गना पुण्यपादो पावनि पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः यज्ञरूपा यज्ञ भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सुकुमारीसवर्णकः मानिनीमन्दरधरो सावित्री जन्मवर्जितः मन्त्रगोप्त्री महिश्वासो योगिनी योगवल्लभः जयप्रदा जयकर रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्ना लक्ष्म्या नारायणस्य च यः पठि प्रातरुत्थाय सर्वदा विजयी भवेत् ॐ श्रीविष्णु कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुक्षिरब्धीतनयाचितः इन्दिरा पुण्डरी गरुडवाहनः रमाङ्गरुडवाहनः भर्गविशेषपर्यङ्को विशा जनार्दनः स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखिप्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः भक्तप्रिया दानवार्य अम्बिका मधुसूदनः वैष्णवी ेवकी पुत्रो रूक्मिणी केशिमर्दनः वरलक्ष्मी जगन्नाथ किरवाणी हलायुधः नित्या सत्यव्रतो गौरीश्री कान्ता सुरेश्वरः नारायणी ऋषिकेश पद्महस्ताव त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णानिरीश्वरः सतीपिता वर्षान्ता वनमाली क्षमानगः नगः जयप्रदा बलिध्वंसि वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो मायाकंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रह क्रमामुकुन्द सुमुखि मुचुकुन्द वरप्रदः वेदवेद्याब्धिजा माता सुरूपार्तेन्दुलोचनः पुण्याङ्गना पुण्यपादो पावनी पुण्यके कीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्ता भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सवर्णकः मानिनी धरो सावित्री जन्मवर्जितः मन्त्रगोप्त्रि महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्ना नारायणस्य च यः पठित्रा सर्वदा विजयी भवे